വാസുദേവായ ധീമഹി യാശകം എട്ട് നൈമിത്തിക പ്രളയവും നാഭി കമലത്തിൽ നിന്ന് ബ്രഹ്മാവിൻ്റെ ആവിർഭാവവും ब्रह्मा भूयस्त्वत् एवाप्यवेदा सृष्टिं चक्रे पूर्वकल्पोपमाना सोऽयं चतुर्युगसहस्रमिदा न्यहानि तावन्विदाश्च रजनीर्बहुशोनिनाय निद्रात्यसौ यि निलीय समं स्वसृष्टैर्नैमित्यगप्रलयमाहुरदोस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां स्ति तदापि सृष्टिः पञ्चाशदप्तमधुना स्ववयोर्धरूपमेकं परार्धमतिवृत्यै वर्तते स्व तत्रान्ध्यरात्रिजनितान् कथयामि भूमन् पश्चादिनावतरणे च सरोजयोनि दिनावने सरोजयोनिसुषुप्तिकामस्त्वयि सन्निले जगन्दि च त्वजरं समेयुस्तदेतमेगार्णवमासविश्वं तवैव वेषे भणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनित्रापरिं त्रिरात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोध इत्यादिशता किलादौ त्वया परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्विती कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधय किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सुष्मात्मदयानि चान्दहस्ति विश्वेषु ददाधदृष्टिन् तदस्त्वदीयादै नाभिरन्द्रादुदं किञ्चन दिव्यपद्मं निली निशेषपदार्थमाला संक्षेपरूपं मुकुलाय मानम् तदेतदम्भोरुह कुड्मलं ते कले बरात्तो ये प्ररूढं बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्द्वान्तमलं न्यक्रन्द सम्भुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृदे सरोजे स पद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननु पात्मकल्प मित्थमुत्थापितपद्मयोनिः आनन्दभूमा मम रोगराशीं निरुद्धिवातालय वासविष्णु